शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजभक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमद आनन्दो सुरानन्दो मदोत्कटः हेरम्बशम्बरशम्भुर्लम्बकर्णो महाबलः नन्दनालम्पटो भीमो मेघनाथो गणञ्जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिर्प्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रयः सिद्धिपतिः सिद्धिः सिद्धिविनायकः विघ्नो तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः शकलः संमितामितः कूष्माण्डगणसम्भूतर्दुर्जयो दुर्जयो जयः भूपतिर्भुवनेशश्च भूतानाम् पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणः कविः कवीनामृषभो ब्रह्मण्यो ब्राह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः कराहरिध्वस्तसिन्धुसलिलो पूषदन्तभित् उमाङ्गकेळी कुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डली हारी वनमाली मनोमयः वैमुख्यः तदृश्यश्रीः पादाहत्यादितक्षितः सद्यो जातः स्वर्णभुजो मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो भुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिध्वजी देवदेवस्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्रदिनाम्बरा इच्छाशक्तिधरो देवत्राता दैत्यविवर्धना शम्भुवक्त्रोद्भवः शम्भुकोपघ्नः शम्भुहास्यभोः शम्भुतेजः शिवाशोकहरी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्थुनी भवः यज्ञकायो महीनादो गिरिवर्षशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्मवूर्ध्नाकुच्छ्रुतिः ब्रह्माण्डकुम्भचिद्व्योम फालसत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरथो धर्मो धर्मिष्ठो नाम बृंहितः ग्रहर्षदशवो वाणी जिह्वो वासवनासिकः कुलाचलाम्पः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलिको तारकानखः भ्रूमध्यसंस्थिरकरो ब्रह्मविद्यामदोत्कटः व्योमनाभश्रीहृदयो मेरुपृष्ठोर्नवोदरः कुक्षिस्थयक्षगन्धर्वरक्षकिन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलो रुदग्रजानुकः पातालजङ्घो मुनिपत्कालाङ्गुष्ठत्रयीतनुः
ज्योतिर्मण्डलम् लाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशायी वियत्केळिसरोरुहः सद्भक्तध्याननिगडो पूजावारिनिवारितः प्रतापेकाश्य पसुतो गणपो विटपी बली यशस्वी धार्मिक सोजा प्रमथ प्रमथेश्वर चिंतामणिद्रीपपति कल्पद्रुमवनालय रत्नमंडप मध्यस्थो रत्न सिंहासनाश्रय तीव्रशिरोधृत पदर्ज्वालिनी मौलिलालिता नंदानंदित पीठश्रीर्भोगदा भूषितासन सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नसूत्या नित्यवतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः विपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्फः संवृतपार्ष्णकः पीनजङ्घाश्शिष्ठजानुस्थूलरूपोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिर्पीनवक्षार्बृहद्भुजः पीनस्कन्धोकम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गरक्षदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूरकर्णो निबिडमस्तकः स्तम्भकाकारकुम्भाग्रोरत्रमौळिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटको सर्पग्रेवेयकाङ्गदः सर्पकक्षोरराबन्धो सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्ततालवोष्ठपल्लवः श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरश्वेतचामरबीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणभूषाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः सर्वदैककरशार्ङ्गी बीजापूरगदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशोधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् कल्पवल्लिधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रवान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधूतानि समूहकः मातुलुङ्गधरो चूतकलिकाभृत्कुठारवान् पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोहरः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गरतिकन्दर्प पश्चिमः आमोदमोद जनन स्वप्रमोद प्रमोदनः समेधित समृद्ध श्रीर्बुद्धिः सिद्धि प्रवर्तकः दत्त सौमुख्य सुमुखः कान्ति कन्दलिताश्रयः मरणावत्याश्रिताङ्घ्य कृत वैमुख्य दुर्मुखः विघ्न सम्पल्लतोपघ्रो नदोन्निद्रमदद्रवः विघ्न कण्विघ्न चरणो द्राविणी शक्ति सत्कृतः तीव्र प्रसन्न नयनो ज्वालिनी पालनैकलिक मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रश्री अधिष्ठित वसुन्धरः वसुधारामरो मोद महाशङ्खनिधि प्रभुः नमद्वसुमली मौळि महापद्मनिधि प्रभुः सर्वसद्गुरु संसेव्य शोचिष्केश हृदाश्रयः ईशानमूर्धा देवेन्द्र शिखः पवननन्दनः उग्रः प्रत्यग्र नयनो दिव्यास्त्राणाम् प्रयोगवान् ऐरावतादि सर्वाशा वारणा वरुण प्रियः वज्राद्यस्त्रपरिवारो गणचण्ड समाश्रयः जयो जय परिवारो विजयो विजयावहः अलितार्जित पादाब्जो नित्या नित्यावतंसितः विलासिनी कृतोल्लास शौण्ये सौन्दर्य मण्डितः अनन्तानन्त सुखद सुमङ्गल सुमङ्गलः
इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः कुभगा संश्रितपदो ललिता ललिताश्रयः कामिनी कामनः कामो मानवीकेलिलालितः सरस्वत्याश्रयो गौरी नन्दनश्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जो हुम्बी स्तुङ्गसशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताभिकृतावासो मधुघास्थिरलोचनः उच्छिष्टगण उच्छिष्टगणेशो गणनायकः सर्वकालिकसंसिद्धिर्नित्यशैव दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयोऽन्तरामरः अनाविलो प्रतिरथो अच्युतो अमृताक्षरः अप्रतर्क्योऽक्षयो जय्यो अनाथश्च अनामयः अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः अनाकारोऽभिभूम्यग्निबलघ्नो व्यर्ततिक्षणः आधारपीठ आधार आधाराधेयवर्जितः आखुवाहनकेत्राशा पूरकाखुमहारणः इक्षुसागरमध्यस्थो इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतीः इन्द्रीवरदलश्यामो इन्दुमण्डलदर्शनः इन्द्रप्रिय इडाभाग इडाधाम्नेन्निराप्रियः इक्ष्वाकुविघ्नविध्वंसि इति कर्तव्यपेप्सितः ईशानमौलिरीशान ईशानसुत ईशघः ईशणत्रयकल्पान्त इह मात्रविवर्जितः उपेन्द्र उडुपन्मौलिरुडेरकबलिप्रियः उन्नतावन उत्तुङ्ग उदरस्त्रिदलाग्रणीः ऊर्जस्वामज्वलतमो ऊहापोह दुरापधः ऋग्यजुःसाम सम्भूतिबुद्धिः सिद्धिप्रवर्तकः ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः स्वभक्तविघ्ननाशश्च मरद्विच्छक्तिलोपकृत् विमुखार्चानाविलुप्तः श्रीलोताविस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः एजिताखिलदैत्यश्रीरेजिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः ऐरम् मदनमोन्मेष ऐरावतनिभालनः ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः औदार्यनिधिरौद्धत्य धुर्य औन्नत्यविग्रहः सुरनागानामङ्कुशश्च सुरविद्विषमङ्कुशः असिवस्तविनर्गान्तपादेषु परिकीर्तितः कमण्डलुधरः कल्पो कपर्दीकलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बकोरकाकारो कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकोकटिसूत्रभृत् खर्वो खड्गप्रियो खड्गी खतान्तस्थः खनिर्मलः कर्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुहागमनिरूपितः गुहाशयो गुहाद्धिस्थो गुरुगम्यो गुरुर्गुरुः घण्टाघर्घरिकामाली घण्टकुम्भो घटोदरः चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणिचर्वणलालसः छन्दश्छन्दोपपुच्छन्दो दुर्लक्षो छन्दविग्रहः जगद्यो निर्जगत्साक्षि जगदीशो जगन्मयः जपो जपवरो जप्यो जिह्वा सिंहासनप्रभुः झलज्झलोल्लसद्दानझङ्कारिभ्रमराकुलः टङ्कारस्थारसंवर्या वामकारिमणिनूपुरः तापत्रयनिवारी च सर्वमन्त्रैकसिद्धिदः धुण्डिमुण्डोडाकिणीलोडामरोडिण्डिमप्रियः ढक्कारिनादमुदितो ढौको ढुण्डिविनायकः तत्त्वानाम् परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः
स्थाणुस्थाणु प्रियस्थाता स्थावरो जङ्गमो जगत् दक्षयज्ञप्रथमनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः दन्तप्रभिन्नाभ्रमलो दैत्यवारणवारणः दंष्ट्रालग्नद्विपघटो देवार्थमृगजाकृतिः धनधान्यपतिर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटोऽध्येयो ध्यानोऽध्यानपरायणः नन्द्यो नन्दिप्रियो नादोपदमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्या नित्यो निरामयः परम् व्योम परम् धाम परमात्मा परम् पदः परात्परः पशुपतिः पूर्णमोदकसारवान् पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः प्रमाणप्रत्ययातीतो प्रणतार्तिनिवारणः फलहस्तो फणिपतिः भेत्यारफणितप्रियः बाणार्चिताङ्घ्रियुगलो बाणकेली कुतूहली ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मविप्रियः बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदभक्तमनोरमः मेखलवान् मन्दगतिर्मतिभक्तमलेक्षणः महाबलो महावीरो महाप्राणमहामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षा रक्षाकरो रत्र गर्भो राज्यसुखप्रदः लक्षो लक्षप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः लास्यप्रियो लास्यपदो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वदश्चक्षुर्विधाता विश्वतो मुखः वामदेवो विश्वनेता वज्री वज्रनिवारणः विश्वबान्धवविष्कम्भधारो विश्वामरप्रभुः शब्दब्रह्मशमप्राप्तो शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयो शरण्यो शिखरीश्वरः षड्ऋतुकुसुमस्रग्निशराधारो षडक्षरः संसारवैद्यः सर्वज्ञो सर्वभेषजभेषजः सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः साक्षी समुद्रमथनो स्वसंवेद्यः स्वदक्षिणः तदन्तः सत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्तिपिशाचीशो हवनो हव्यकव्यभुक् हव्यो हृतप्रियो हर्षो हृल्लेखामन्त्रमध्यगः क्षेत्राधिपो क्षमाभर्ता क्षमापरपरायणः क्षिप्रक्षेमकरो क्षेमानन्दो क्षोणीसुरद्रुमः धर्मप्रद्रोऽर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवतो भुक्तिमुक्तिफलप्रदः अभिरूपकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषघ्नो पुत्रपौत्रदः मेधादो कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रसादनः पराभिचारशमनो दुःखभञ्जनकारकः लवस्त्रुणिः कलाकाष्ठा निमेषो घटिमुहोत्तकः प्रहरश्च दिवानक्तो अहोरात्रो अहर्निशः पक्षो मासायनो वर्षायुगः कल्पो महालयः राशिस्तारातिथिर्योगो वारः कर्ण अंशकः लग्नोऽहोराकालचक्रो मेरुः सप्तर्षयध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शनीरविः कालसृष्टिस्थितिर्विश्वस्थावरो जङ्गमो जगत् भूरापोऽग्निर्मरुद्व्यो वा हङ्कृते प्रकृतिः पुमान् ब्रह्म विष्णुः शिवो रुद्रवीशशक्तिः सदाशिवः त्रिदशाः पितरः सिद्धा यक्षो रक्षाश्च किन्नराः साध्या विद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरिताः शैला भूतो भव्यो भवोद्भवः
साङ्ख्योपातञ्जलो योगः पुराणश्च श्रुतिस्मृतिः वेदाङ्गाश्च सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वो काव्यनाटकः वैखानसो भागवतो मानुषो पाञ्चरात्रकः शैवः पाशुपतः कालमुखो भैरवशासनः शाक्तो वैनायकः सौरो जैनभूर्जगः संहितः सदसद्व्यक्तरव्यक्तः सचेतनरचेतनः बन्धो मोक्षः सुखो भोगो योगः सत्य अणुर्महात् स्वस्ति ॐ रूप षड्रूप खड्गभ्रूश्च स्वधामयः स्वाहारूपश्रौ षड्रूपो वो षड्रूपो वषण्मयः ज्ञानविज्ञान आनन्दो बोधः संविच्छमो यमः एको एकाक्षरो एक एकाक्षरपरायणः एकाग्रधोरेकवीरो एकानेकस्वरूपधृत् द्वियोगोद्विभुजो द्व्यक्षो द्विरदोद्विपरक्षकः द्वैमादुरद्विपदनो द्वन्द्वातीतद्वयादिकः त्रिधामाश्रीकरो त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादित्रिशक्तीशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः चतुर्विधोपायकरो चतुर्विधफलप्रदः चतुरानसम्प्रीतश्चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीतो चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यो पञ्चकृत्यकृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चताळः पञ्चकरो पञ्चप्रणवभाविकः पञ्चब्रह्ममयस्फूर्तिः पञ्चाभरणवारितः पञ्चभक्ष्यप्रियः पञ्चवारः पञ्चशिवात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिछेदकः षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखषण्मुखभ्राता षट्चक्रिपरिवारितः षड्वैरिवर्गविध्वंसी षडोर्मिधयभञ्जनः षट्तर्कदोरः षट्कर्म निरतः षड्रसाश्रयः सप्तपातालचरणः सप्तद्रीपोरुमण्डितः सप्तस्वर्लोकमकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तऋषिगणमण्डितः सप्तछन्दोनिधिः सप्त होताः सप्तस्वराश्रयः सप्ताभिगेणिकासारः सप्तमातृनिषेवितः सप्तच्छदामोदमदः सप्तछन्दोमुखप्रियः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणः अष्टाङ्गयोगफलभुक् अष्टपत्राम्बुजाननः अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरवसंसेव्य अष्टवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यः विप्रियः नवनागाननाभ्यासी नवनिध्यनुशासिता नवद्वारघनाधारो नवधारनिकेतनः नरनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गनवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशादिरुद्रैः संस्तुत एकादशाक्षरः द्वादशोद्दण्डदोद्दण्डद्वादशाङ्कनिकेतनः त्रयोदशभिदाखिन्न विश्वे देवाधिदैवतः चतुर्दशेन्द्रप्रभवो चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्यश्चतुर्दश जगत्प्रभुः साम पञ्चदशो पञ्चदशी शीतांशुनिर्मलः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः सप्त सप्तदशी सप्तदशः सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादश पुराणकृत् अष्टादशौषधिस्रष्टा अष्टादशमुनिस्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः एकविंशः पुमान् एकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितालेशः सप्तविंशतियोगकृत्
द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाक्रतः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कशातनुः नवदेकोन पञ्चाशन्मरुद्वर्गनिरर्गणः पञ्चाशदक्षरश्रेणिः पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणिस्त्रिषष्ट्यक्षरसंश्रयः चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतमखः शतपत्रायते क्षणः शतानेकः शतधृतः शतधारवरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सहस्रनाम संस्तुत्यः सहस्राक्षबलावहः हणमण्डलसाहस्रफणिराजकृतासनः दशसाहस्रफणाभृत्फणिराजकृतासनः अष्टाशीतिसहस्रौघमहर्षिस्तोत्रयन्त्रितः महाकायो महात्मापि चण्डिलश्चेष्टदोरसः आधारोऽसौ वेदमयो हेरम्भस्कन्दमोर्वजः लक्षाधीशप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशितः चतुराशीतिलक्ष्याणाम् जीवानाम् देहसंस्थितः कोटिसूर्यप्रतिकाशः कोटिचन्द्रांशुनिर्मलः कोटियज्ञप्रमथवः कोटियज्ञफलप्रदः शिवा भवाद्यष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तदेवतासेव्यरनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः।